ओम नमो भगवते वासुदेवाय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयादितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकव्ये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतयोतरवो विनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्मानुभावमखिलश्रुतिसारमेकमध्यात्मकं मतिदितेश्चदां तमोदं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साकपदक्रम उपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतिर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमुषु पूरुषः भुङ्क्ते गुणा षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अथ द्वितीयोऽध्यायः। श्रीशुकौवाच एवं ते भगवद्दूता यमदूताभिभाषितम् उपधार्या ददान् राजन् प्रत्याहुर्नयकोविदाः। विष्णुदूता ऊजुः अहो कष्टं धर्मदृशाम् अधर्मस्पृशते बशवाम् यत्रादण्ड्येष्व पापेषु दण्डो यद्रियता वृथाम्। प्रजानां पितरो ये च शस्तारः साधवः समाकां यदि स्यातेषु वैषम्यं कं यान्ति शरणं प्रजाः। यद्यादाचरति श्रेयर् इदस्तत्तदेहदे स प्रमाणं कुरुदे लोकस्तदनुवर्ते यस्याङ्गे शिर आदाय लोकस्वविधि निर्वृतः स्वयं धर्मम् अधर्मं वा न हि वेद यदा पशुः सक्कदं न्यर्पितात्मानं कृतं मैत्रम् अचेतनं विश्रम्भणीयो भूतानां सकृणो दुर्महर्दिदधि अयं ती कृतनिर्वेश जन्मकोड्याः सामपि यद् एजाहारविवशो नाम स्वस्त्ययनं हरेः वेदेनैव ख्यनोनस्य कृतं साधश्कि निष्कृतं यदा नारायणायेदि जगादच्चतुरक्षरं स्तेन सुरोपो मित्रदृक् ब्रह्मा गुरुकल्पकः श्रीराजपितृगो हन्ते ये च पादनिगनोपरे सर्वेषाम् अपि ख्यापदाम् इष एव सुनिष्कृतं नाम व्याकरणं विष्णोः यदः सद्विषयो मतिः न निष्कृतैर्दुदैर्ब्रह्मावधिः तदा विशुद्ध्यैक्यत् कवान् प्रदानिधिभिः यदा हरेर्नाम परे तदुकृतिः तद् उत्तमश्लोकगुणोपलम्बकं नैकान्तिकं तदिकृतेऽपि निष्कृते मनः पुनर्धावति चेत सत्पदे तल्कर्मन्यर्खापदं दीप्सदा हरेः गुणानुवदः खलु सत्त्वभावना अदैनं मापयनद कृदाशेषाक निष्कृतं यदसौ भगवान् नाम म्रियते मानसमगृहीत् साङ्केत्यं परिहास्यं वा स्तोभं हेळनमेव वा वैकुण्ठं नाम गृहाणाम् अशेषाखरकं विदुः। पतितस्तखिलतो भग्नः सन्दष्टस्तत आहतः हरीरित्यवशेनाः पुमानार्हति यातनां गुरूणां च लघूनां च गुरूणि च लघूनि च प्रायश्चित्तानि पापानां ज्ञातोक्तानि महर्षिभिः तैस्तानानि पूयन्ते तपोदानजपादिभिः न अधर्मजं तत्हृदयं तदपीशाङ्कृसेवया अज्ञानाददानानात् उत्तमश्लोक नाम यत् सङ्कीर्तिमकं पुंसा देहे दहे देदो यदा नलः यदा गतं वीर्यत्तम् उभयुक्तं यदृच्छया अनाजदोऽप्यात्मगुणं कुर्यात्ममन्त्रोऽप्यदुदाहृतः। श्रीशुक उवाच त एवं सुविनिर्णयः धर्मं भागवतं नृप
तं याम्यपाशा निर्मुच्य विप्रमृत्युरमूचतान् इति प्रत्युदिदायाम्या दूदाया त्वायमान्तिके यमराज्ञे यदा सर्वम् आचक्षुरिरन्दमा द्विजपाशाद्विनिर्मुक्तो गदभी प्रकृतिं गदः भवन्दे शिरसा विष्णोः किङ्करान् दर्शनोत्सवः तं विवक्षुमभिप्रेत्य महापुरुष किङ्कराः सहसा पश्यदस्तस्य तन्त्रान्तर्दधिरेणः अजामिळोपाप्यदाकर्ण्य दूतानां यमकृष्णयोगो धर्मं भागवतं शुद्धं त्रैविध्यं च गृणात्रयं भक्तिमान् भगवत्याशु महात्म्यश्रवणादरेः अनुतापो महानासीत् स्मरदो शुभमात्मनः अहो मे परमं कष्टम् अद्भुतविजितात्मनः येन विप्लाविदं ब्रह्म वृषणां जायदोत्मनाम् दिक्मां विगर्हितं सद्भिः दुष्कृतं कुलजज्जलं हित्वा बालां सदीं योगं सुरापामसदीमगां वृद्धावनादौ पितरौ नान्यबन्धु तपस्विनौ अहो मयाधुना त्यक्त्वा अवृद्धज्ञेन नीचवत् सोऽहं व्यक्तं वदिष्यामि नरके दृशदारुणे धर्मज्ञाकामिनो यत्र विदन्ति यमयातनाः किमिदं स्वप्न अहोसित् साक्षात् इष्टम् इहाद्भुतं क्व याता अद्यते ये मां प्रकर्ष्यन् पाशपाणयः अदत्ते क्व गदा सिद्धाः चत्वारश्चादुदर्शनाः व्यमोजयन्नीयमानं बद्ध्वा पाशैरदो भुवः अदाभिमे दुर्भगस्य विबुद्धोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यदा म्रियमाणस्य नाशुचेर्विर्षलीपदेः वैकुण्ठनामग्रहणं जिह्वा वक्तुम् इहार्हति क्व चाहं कितवः पापो ब्रह्मज्ञो निरपत्रवः क्व च नारायणेत्यद्य भगवान् नाम मङ्गलं सोऽहं तदा यदिष्याम यदच्चित्तेन्द्रियानलः यदा न भूय आत्मानम् अन्धे तमसि मज्जये विमुच्यतमिमं बन्धम् अविद्याकामकर्मजं सर्वभूतसुहृच्छान्दो मैत्रगः करुण आत्मवान् मोजये ग्रस्तमात्मानं योषि मन्येत्ममायया वृकीडतोदयैवाकं क्रीडामृग इवादमः ममाहम् इति देहादौ हि त्वाम् इत्यार्थमदं दास्ये मनो भगवति शुद्धं तत्कीर्तिनादिभिः श्रीशुकौवाच इति जातस्सु निर्वेदः कृष्णसङ्गेन साधुषु गङ्गाद्वारम् उपेयाय मुक्तसर्वानुबन्धनः सत्तस्मिन् देवसदन आसीनो योगमाश्रितः प्रत्याघातेन्द्रियग्रामो युयोज मन आत्मनि तदो गुणेभ्य आत्मानं वियुज्यात्मसमाधिना युयुजे भगवदात्मनि ब्रह्मण्यन्नुभावतात्मनि यह्युर्पारदधीस्तत्निर्अद्राक्षीत् पुरुषान् पुरः उपलभ्योपलब्धान् प्राग्वन्दे शिरसा द्विजः हित्वा कळेबरं तीर्थे गङ्गायां दर्शनादनु सद्यस्वरूपं जागृहे भगवत्पार्श्ववर्तिनां सागं विहाय सा विप्रो महापुरुष किङ्करैः हैमं विमानमारुह्य ययौ यत्र श्रियपदिः एवं स विप्लावित सर्वधर्मा दास्यापदिपदिदो ग्रह्य कुर्मणा निपात्यमानो निरये हतव्रतः सद्यो विमुक्तो भगवान् नाम गृह्णन् नादः परं कर्म निबन्धकृन्दनं मुमुक्षतां तीर्थपदानुकीर्तनात् न यत् पुनः कर्मसु सज्जते मनो रजस्तमोभ्यां कपिलं तदोऽन्यदा य एवं परमं गुह्यम् इतिहासम् अखापहं शृणुया श्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं याति नेक्षिता यमकिङ्किरैः यद्यप्यमङ्गलो मर्त्यो विष्णुलोकमहीयते म्रियमाणो हरे नाम गृणन् पुत्रोपचारितम् अजामिळोऽप्यगाधाम किं पुनः श्रद्धया गृणन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिळोपाख्याने द्वितीयोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. Thank you.